ओम श्री परमात्मने नमः। सर्वं श्रीकृष्णार्पणमस्तु। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वागीशाद्य सुमनसः सर्वार्थानामुपक्रमे यं तत्त्वा कृतकृत्यास्य यततं नमामि गजाननम्। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धेर्भवतु मे सदा। पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम्। वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् कथानादम् को न याति परां गतिम्। यः पिबन् सततं रामचरितं ऋतसागरम् अतृप्तस्तं मुनिं वन्दे प्राशे प्राशेत समकल्मषम्। ध्यानम् अञ्जनानन्दनं वीरम् जयकेशोपनाशनम् कपीशमक्षहन्तारम् वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धो सलिलम् अशोकवह्निं जनकात्मजाय आञ्जनेयमधिपाटलाननम् काञ्चनात्रिमणीय विग्रहम् पारिजाततरुमूलवासिनम् भावयामि भवमाननन्दनम्। यत्र यत्र रघुनाथकीर्तनम् तत्र तत्र कृतमस्तकाञ्जलिम् किं नमत राक्षसांसकम् मनोजवन्मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् आत्मजं युद्धमुख्यं श्रीरामदूतं शिरसा नमामि। श्रीराधामर्दानम् पुंसि छाते दशरथात्मजे वेदप्राच्ये दशरथासीत् साक्षात् रामायणात्मनां वैदेही सहितं सुरतले हैवे भामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परम् व्याख्यान्तम् भरतातिथिः परिवृत्तं रामं भजे श्यामलम्। तव स्वाध्याय निरतं तव श्रीवाक्पिताम्बरम् नारदं परिभ्रश्च वाल्मीकिर्मुनिभुङ्कवम् पूर्वस्मिन् साम्प्रतं लोके गुणवान् कस्य वीर्यवान् धर्मश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्त सर्वभूतेषु गोहितः विद्वान् कः समर्थश्च कच्छैव प्रियदर्शनः आत्मवान् गोजितक्रोधो द्युतिमान् को न सूयकः कस्य बिभ्यति देवास जातरोक्षस्य संयुगे एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हिमे मर्षेत्वं समर्थोऽसि ज्ञातुमेवं विधं नरं श्रुत्वा चैदत्रिलोकज्ञो वाल्मीके नारदो वचः श्रूयदामिति चामन्त्र्य प्रकृष्टो वाक्यमब्रवीत् बहवो दुर्लभा चैव ये त्वया कीर्तिदा गुणाः मुने वश्याम्यहं भूत्वा दैर्युक्तः श्रूयधां नरः इक्ष्वाकुः वंशप्रभवो रामो नाम जनश्रुतः नियतात्मा महावीर्यो द्युतिमान् तृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् धृति निबर्हणः विपुलांशो महाबाहु गम्भुग्रीवो महाहनुः
महोरस्को महेश्वासो गूढजत्रिरन्दमः आजानुबाहुशुशिरा सुललाटसुविक्रमः समसमविभक्ताङ्गः स्निग्धवर्णप्रतापवान् पीनवक्षविशालाक्षो लक्ष्मीवांशुभलक्षणः धर्मज्ञ सत्यसन्तश्च प्रजानां सहिते रतः यशस्वी ज्ञानसम्पन्नः सुशीर्वश्यः समाधिमान् प्रजापतिसमा श्रीमान् ताता रिपुनिषूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदाङ्गतत्त्वज्ञो धनुर्वेदे वेदे च निष्ठितः सर्वशास्त्रतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः आदिनात्मा विचक्षणः सर्वदापि गितः सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सतैव प्रियदर्शनः स च सर्वगुणोपेदः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना च दृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्नि शत्रुक्रोधे शमया पृथिवीशमः तनतेन समस्त्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं ज्येष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतिः प्रियकाम्यया यौवराजेन शय्योक्तम् ऐषत्प्रीत्या महीपतिः तस्याभिषेकसम्पारान् दृष्ट्वा पार्यात कैकेयी पूर्वं तत्तवरा देवी वरमेण मया चद विवासनं च रामस्य परतस्याभिषेचनं सत सत्यवचनात् राजा धर्मपाशेन शय्यतः विवासयामास सुधं रामं दशरथप्रियं स जगामवनं वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्या प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजकामः लक्ष्मणो नुजकामः स्नेहात् विनयसम्पन्नः स्मि स्मि स्म स्मित्रा सिम् सुमित्रा सुमित्रानन्दवर्तनः भ्रातरं दहितो भ्रातुः सौभ्रात्रमनुदर्शयन् रामस्य दहिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताभ्यनुगता रामं शशीनं रोहिणी यथा पौरैरनुगतो दूरं वित्रा दशरथेन च शृङ्गिवेरपुरे सूदं गङ्गाकूले व्यसर्जयत् कुहमासाद्य धर्मात्मा निषादादिपतिं प्रियं गुहेन सहितो रामो लक्ष्मणेन च सीतया देवनेन वनं गत्वा नतीस्थित्वा बहूदकाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसतं कृत्वा रममाणवनेत्रियः देवगन्धर्वशङ्काशः
तत्र तेऽन्यवसन् सुखं चित्रकूटं गते रामे पुत्रशोकातुरस्तथा राजा दशरथः स्वर्गं जगाम विलपन् सुखं मृतते तस्मिन् वरदो वसिष्ठप्रमुखैर्द्विजैः नियुज्यमानो राज्याय नैच्छत् राज्यं महाबलः स जघामवनं वीरो रामपादप्रसादकः गत्वा तु स महात्मानं रामं सत्यपराक्रमम् अयाचत् भ्रातरं रामम् आर्यभावपुरस्कृतः त्वमेव राजा धर्मज्ञ इति रामं वचो ब्रवीत् रामोऽपि परमोदारकः सुमुखः सुहायशाः न चैतत्विदुरादेशात् राज्यं रामो महाबलः पातुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः निवर्तयामास ततो भरतं भरताग्रजः सगाममनवाप्यैव रामपादौ उपस्पृशन् नन्दिग्रामे करोत् राज्यं रामागमनकाङ्क्षया कथेतु परते श्रीमान् सत्यसन्तो जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेग्राग्रो दण्डकारन् प्रविवेशः प्रविश्यतु महारण्यं रामो राजीवलोचनः विराधं राक्षसं हत्वा शरभङ्गं ददर्शः सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यवचनाच्चैव जग्राह इन्द्रं शरासनं खड्गं च परमप्रीतः स्तूणी चाक्षयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसां स तेषां प्रतिशुश्राव राक्षसानां तदा वने प्रतिज्ञातश्च रामेण वधः संयति रक्षसां ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखा वाक्यात् उद्युक्तान् सर्वराक्षसान् खरं त्रिशिरसं चैव दूषणं चैव राक्षसं निजघानरणे रामः तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां रक्षसां निहतान्यासन् सहस्राणि चतुर्दश ततो ज्ञातिवधं कृत्वा रावणः क्रोधमूर्छितः सहायं वरयामास मारीचं नाम राक्षसं वार्यमाणः सुबहुशो मारीचेन स रावणः न विरोधो बलवतां क्षमो रावणतेन ते अनादृत्य तु तद्वाक्यं रावणः कालचोदितः जगाम सह मारीचः तस्याश्रमपदं तदा तेन मायाविना दूरम् अपवाह्य नृपात्मजौ जहार भार्यां रामस्य गृध्रं हत्वा जटायुषं गृध्रं च निहतं दृष्ट्वा कृतां श्रुत्वा च मैथिलीं राघवः शोकसन्तप्तो विललापाकुलेन्द्रियः ततस्तेनैव शोकेन गृध्रं दग्ध्वा जटायुषम् मार्गमाणो वने सीतां राक्षसं सन्ददर्शः कबन्धं नाम रूपेण विकृतं घोरदर्शनं तन्निहत्य महाबाहुः ददाह स्वर्गतश्च सः स चास्य कथयामास
शबरीं धर्मचारिणीं रमणां धर्मनिपुणाम् अभिगच्छेति राघवम् सोऽभ्यगच्छन्महातेजाः शबरीं शत्रुसूदनः शबर्या पूजितस्यं यज्ञ रामो दशरथात्मजः पम्पातीरे हनुमता सङ्गतो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वं शंशद्रामो महाबलः आदितस्तद्यथा वृत्तं सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः चकार सख्यं रामेण प्रीतः सैवाग्निसाक्षिकम् ततो वानरराजेन वैराणकथनं प्रति रामाया वेदितं सर्वं प्रणयात् दुःखितेन च प्रतिज्ञातं च रामेण तदा वालिवदं प्रति वालिनश्च बलं तत्र कथयामास वानरः सुग्रीवशङ्गितश्चासीत् नित्यं वीर्येण राघवे राघव प्रत्ययार्थं तु गुण्डुबेकायमुत्तमम् दर्शयामास सुग्रीवो महापर्वतसन्निभम् उत्स्मयित्वा महाबाहुः प्रेक्ष्य चास्ति महाबलः पादाङ्गुष्ठेन चिक्षेप सम्पूर्णं दशयोजनम् विभेद च पुनस्तालान् शब्दैकेन महेशुना गिरिं रसातलं चैव जनयन् प्रत्ययं तदा ततः प्रीतमनास्तेन विश्वस्तः समः कपिः किष्किन्धां रामसहितो जगाम च गुहां तदा ततो गर्जत्तरिवरः सुग्रीवो हेमपिङ्गलः तेन नातेन महतः निर्जगाम हरीश्वरः अनुमान्य तदा तारम् सुग्रीवेण समागतः निजगान च तत्रैनं शरेणैक्येन राघवः ततः सुग्रीववचनात् हत्वा वालिनमाघवे सुग्रीवमेव तत्राचे राघव प्रत्यपादयत् ससत्सर्वान् समानीय वानरान् वानरर्षभः दिशः प्रस्थापयामास तितृशूर्जनगात्मजाम् ततो गृत्रस्य वचनात् सम्पादेर्हनुमान् बली शतयोजन विस्तीर्णं बुब्लुवे लवनार्णवम् तत्र लङ्गां समासाद्य पुरीं रावणपालितां ततश्च सीतां ध्यायन्तीम् अशोकवनिकां कदाम् निवेदयित्वा विज्ञानं प्रवृत्तिं विनिवेद्य च समाश्वास्य च वैदेहीं मर्दयामास तोरणम् पञ्चसेनाग्रगान् हत्वा सप्तमन्त्री सुदाग्नपि शूरमक्षं च निष्पिक्ष्य ग्रहणं समुपाकमत् अस्त्रेणोत्मुक्तमात्मानं ज्ञात्वा बैतात्महात्मरान् मर्शयन् राक्षसान् वीरो यत्रिणस्तान् यदृच्छया ततो दत्त्वा पुरीं लङ्गां मृत्ते सीतां च मैथिलीं रामाय प्रियमाख्यातुं पुनरायान् महाकविः सोऽभिगम्य महात्मानं कृत्वा रामं प्रदक्षिणं निवेदयदमेयात्मा दृष्टा सीतेति तत्तवः ततः सुग्रीवसहितो गत्वा धीरं महोदधेः समुद्रं शोभयामास शरैरादित्यसन्निभैः
दर्शयामास सात्मानां समुद्रसरितां पतिः समुद्रवचनाच्चैव नलं सेतुमहारयत् तेन गत्वा पुरीलिङ्गां हत्वा रावणमाहवे रामः सीतामनुप्राप्य परां व्रीडामुपागमत् तामुवाच ततो रामः पुरुषं जनसंसदि अमृष्यमाणा सा सीता विवेशज्वलनं सति ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां बभौ रामः संप्रहृष्टः पूजितः सर्वदैवतैः कर्मणा तेन महता त्रैलोक्यं सचराचरं सदेवर्षिगणं तुष्टं राघवस्य महात्मनः अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणं कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेन सुकृद्वृतः भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः भरतस्यान्तिके रामो हनुमन्तं व्यसर्जयत् पुनराख्यायिकां जल्पन् सुग्रीवसहितः तदा पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा नन्दिग्रामे जटां हित्वा भ्रातृभिः सहितो नखः रामः सीतामनुप्राप्य राज्यं पुनरवाप्तवान् प्रहृष्टमुदितो लोकः तुष्टः पुष्टः सुधार्मिकः निरामयो ह्यरोगश्च दुर्भिक्षभयवर्जितः न पुत्रमरणं किञ्चित् द्रक्ष्यन्ति पुरुषा क्वचित् नार्यश्चाविधवा नित्यं भविष्यन्ति पतिव्रताः न चाग्निजं भयं किञ्चित् नाप्सु यज्जन्ति जन्तवः न वातजं भयं किञ्चित् नापि ज्वरकृतं तथा न चापि क्षुद्भयं तत्र न तस्करभयं तथा नगराणि च राष्ट्राणि धनधान्ययुतानि च नित्यं प्रमुदिताः सर्वे यथा कृतयुगे तथा अश्वमेधशतैर्विष्ट्वा तथा बहु सुवर्णकैः गवां कोट्ययुतं दत्त्वा ब्रह्मलोकं प्रयास्यति असङ्ख्येयं धनं दत्त्वा ब्राह्मणेभ्यो महायशाः राजवंशान् शतगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यं च लोकेऽस्मिन् स्वे स्वे धर्मे नियोक्ष्यति दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकं गमिष्यति इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संहितं यः पठेद् रामचरितं सर्वपापैः प्रमुच्यते एतदाख्यानमायुष्यं पठन् रामायणं नरः सपुत्रपौत्र सगुणः प्रेत्य स्वर्गे महीयते पठन् द्विजो व्रागृषभत्वमीयात् स्यात् क्षत्रियो भूमिपतित्वमीयात् वणिग्जनः पन्यफलत्वमीयात् जनश्च शूद्रोऽपि महत्त्वमीयात् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये श्रीमद् बालकाण्डे श्रीरामायण कथा संक्षेपो राम प्रथमः सर्गः समाप्तम्। यश्च श्री हनुमाननुग्रह फलातीनां पुटे लीलया लिङ्गां प्राप्य निशाम्य रामदहितां भङ्क्त्वा वनं राक्षसान् अक्षातीं विनिहत्य
विशक्ष्य सशगं तक्त्वा पुरीं तां पुनः दीर्णाप्तिकपि पीत्युतो यमनमत्तं न रामचन्द्रं भजे। हरे कृष्ण। ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे कृष्ण। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। 3 times extra बनी। श्री वैष्णव एवमेतत् पुरावृत्तम् अज्ञानं भद्रमस्तु वः प्राव्याहरत विस्रब्धं फलं विष्णो प्रबद्धतं लभस्तेषां जयस्तेषां कुटस्तेषां पराभवः येषामिन्दिवरश्यामः हृदय सुप्रतिष्ठितः काले वर्षत पर्जन्यः पृथिवी संस्यशालिनी तेषायं देशभरहितः ब्रह्मणा सन्तु निर्भयाः कावेरी वर्धतां काले काले वर्षतु वासवः श्रीरङ्गनाथो जयत् श्रीरङ्गशीर्ष वत्थतां स्वस्ति प्रजाभ्य परिपालयन्तां न्याय्येन मार्गेण महिषाः गो गोब्राह्मणोऽभ्य शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु मङ्गलं कोशलेन्द्राय महनीय गुणाब्धय चक्रवर्ति तनूजाय सार्वभौमाय मङ्गलम् वेद वेदांत वेद्याय मेघश्यामलमूर्तये पुंसान्मेहन रूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मङ्गलम् पितृभक्ताय सततं प्राक्रूभिः सह सीतया नन्दिधाकिललोकाय रामभक्ताय मङ्गलम् त्यक्तसाकेन वासाय चित्रकूटविहारिणे सेव्याय सर्वयमिनां धीरोधाराय मङ्गलम् सौमित्रिणा सजानक्या चापभानासिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मङ्गलम् दण्डकारण्यवासाय
खण्डितामर शत्रवे रुद्रराजाय भक्ताय मुक्तिधायस्तु मङ्गलम् शदरं सभरि तत्त्वफल मूलाभिलाक्षिणे शौलभ्यपरिपूर्णाय सन्त्वोद्रिक्ताय मङ्गलम् हनुमत्समवेताय हरीशाभीष्टदायिने प्रमथनायास्तु महाधीराय मङ्गलम् श्रीमते रघुवीराय सेतुल्लङ्घितसिन्धवे जितराक्षसराजाय रणधीराय मङ्गलम् आसाद्य नगरीं दिव्याम् अभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलम् मङ्गलाशनसध्वरैः मधाचार्यपुरोगमैः सर्वैष पूर्वैराचार्यैः तत्कृतायातु मङ्गलम् रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्यपारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकीम् हरे जय श्री ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कच्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः